येनाक्षरक्षमाम्नाय मधिगम्यं महेश्वरात् कुरुस्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयं नमस्कृत्य युक्तिः परिभाव्य च वैयाकरणसिद्धान्त कौमुदीयं विरच्यते। आरम्भं कुर्मः। अद्य अस्माकं वर्गस्य 11तमः वर्गः। वयम् अहमिदानीम् एतद् स्क्रीन् शेर् करोमि। यस्, अस्माकं विषयः आसीत् यदा गतसप्ताहे वयम् अत्र स्थगितवन्तः। न भा भू पू कमि गमि प्यायि वेपाम् इति सूत्रं वयम् अन्तिमसप्ताहे दृष्टवन्तः। न भा भू पू कमि गमि प्यायि वेपाम् इति अस्ति। खा धातु भू पू कमि गमि प्यायि वेपाम् इति। तत्र सूत्रस्य विवरणमपि मया कृतमासीत्। अत्र नकारस्य नत्वनिषेधः अस्ति। कृत्यचः इति सूत्रेण यः नकारः भवति नकारस्य स्थाने तस्य नकारस्य अत्र अनेन सूत्रेण निषेधः क्रियते। यदा भा भू पू कमि गमि प्यायि वेप इत्येतेषाम् उपसर्गस्थात् निमित्तात् उत्तरस्य कृस्थस्य नकारस्य नकारादेशः न भवति इति अस्माभिः उक्तं। तत्र भवन्तः जानन्ति, तत्र उदाहरणाय तत्र अहं तस्मिन् दिने उदाहरणद्वयं दर्शितवान्। तत्र किमस्ति, एकं तु भा धातोः प्रभानीयम् इति रूपं दर्शितवान्। तदनन्तरं भू धातोः प्रभवनीयम् इति रूपमपि तत्र दर्शितवान्। उभयत्रापि नकारस्य नकारः भवितुम् अर्हति स्म, परन्तु तत्र अनेन सूत्रेण निषेधः क्रियते। यदा प्रभू इति तत्र अस्ति, प्रभानीयम् इति भा धातोः रूपमस्ति। तदनन्तरं पुनः भू धातोः प्रभवनीयम् इत्यपि तत्र रूपं भवति। तत्र एवमस्ति, अग्रिमः तत्र विषयः अपि मया सूचितः। तत्र एकं वार्तिकम् एवमस्ति। तत्र किमस्ति, पूञः एव इह ग्रहणमिष्यते इति अस्ति। तस्य कारणमपि अहम् उक्तवान्। तत्र पू इति आरभ्यमानः तत्र धातुद्वयं वर्तते। तत्र धातुद्वयमस्ति पू इति। किं भवति तत्र, पूञ्य इति एकधातु, पूञ्यपवने इति एकधातु, अनन्तरं पूङ्पवने इत्यपि एकधातु, धातुद्वयमस्ति। तत्र पूङ्पवने इति भुवादिगणे अस्ति, पूञ्यपवने इति क्रादिगणे अस्ति। एतस्मिन् विषये अपि अहं प्रतिपादितवान्। अत्र अस्मिन् सूत्रे आचार्यः पू इति यदुच्यते तद् पूञः एव इह ग्रहणमिष्यते इति अस्ति। पूञः एव ग्रहणमिष्यते। पूञः ग्रहणमिष्यते इत्युक्ते तत्र प्रथमधातु अस्ति। अर्थात् तत्र पश्यतु, पूञ्यभवने क्रियादिगणे द्वितीय क्रियादिगणे यः धातुः अस्ति तस्य धातोः अत्र उल्लेखः अस्ति। पूञ्यपवने इति धातुः स्वीकरणीयः। भवन्तः जानन्ति, यदा एतस्य एवं भवति, रूपाणि भवन्ति। पश्यतु, पुनाति पुनीतः, पुनन्ति इति उभयपदी अस्ति। तर्हि पुनीते पुनाते इत्यपि रूपं भवति, यथा तत्र क्रादिगणे एष धातु भवति। एतत् धातुविषये विवरणम् अत्र इदानीं दृश्यते। तत्र वयम् अग्रे गच्छामः। तदनन्तरं पूङस्तु तत्र एवमस्ति। तत्र किमस्ति,
ण्यन्तभादीनाम् उपसंख्यानम् इति एकं वार्तिकम् अस्ति तत्र। ण्यन्तभादीनाम् उपसंख्यानं कर्तव्यम्। अर्थात् ण्यन्तभा भू पू कम गम प्याय वेप इति धातूनां तत्र कुतः भवति? ण्यन्तेभ्यः अर्थात् निच् प्रत्ययः यत्र भवति धातुभ्यः ततः चिन्तनीयम् इति तत्र वार्तिककारस्य मतं। वार्तिकं किमस्ति तत्र एकवारं पश्यतु। ण्यन्तभादीनाम् उपसंख्यानम् अर्थात् सूत्रे तु केवलं धातुनिर्देशः अस्ति। भा भू भू इत्यादि केवलं धातुनिर्देशः अस्ति। वार्तिककारः वदति, वार्तिककारस्य मतमस्ति ण्यन्तादपि भवति। ण्यन्ताद् इत्युक्ते निचन्तात्, ण्यन्ताद् इत्युक्ते निचन्तात् इत्यर्थः। यदा वयं जानीमः न प्रेरणार्थक प्रयोजकक्रिया निच् भवति खलु। प्रयोजकः यदा पठति पाठयति वद् तादृश यदा निच् भवति, यत्र निच् भवति तत्र यत्र निच् भवति तत्र तदपि तत्र अन्तर्भवति इत्याशयः। तदपि तत्र अन्तर्भवति इत्युक्ते तत्र निचन्त शब्दानामपि तत्र योगः अस्ति इत्यर्थः। निचन्तानामपि ग्रहणं कर्तव्यम् इति। ण्यन्तानाम् इति ग्रहणं कर्तव्यम्। केवलधातूनां प्रयोगः इति न, तदपि भवति एतदपि भवति, उभयमपि भवति इत्यर्थः। तर्हि एवं तद् ण्यन्तभादीनामपि तत्र करणीयम् इत्यर्थः। तस्य कृते एकम् उदाहरणं दत्तमस्ति। तत्र किम् अस्ति? तत्र प्रभापनीयम् इति अस्ति। प्रभापनीयम् इति अस्ति। प्रभापनीयम् एकम् उदाहरणं दत्तमस्ति। प्रभापनीयम् इति भा धातु, भा दीप्तौ इति धातु वयं जानीमः। भा दीप्तौ वयं प्रथमं दृष्टवन्तः। तत्र किं रूपमासीत्? तत्र प्रभानीयम् इति रूपं वयं दृष्टवन्तः। प्रभानीयम् इति रूपं दृष्टवन्तः। एवमेवं प्रभापनीयम् इत्यपि रूपमस्ति। प्रभापनीयम् प्रभापनीयम् इत्यत्र कथं भवति इति वयं पश्यामः। प्रभापनीयम् इत्यत्र एवमस्ति। एकनिमेषः। तत्र यदा पश्यामः वयं प्रा उपसर्गः तदनन्तरं भा धातु तदनन्तरं निच् प्रत्ययः तदनन्तरं अनीय क्षम्यताम् अनीय इति भवति। अनीय इति भवति। एवमस्ति। प्र धातु प्र उपसर्गः भा धातु ततः निच् भवति तदनन्तरं किं भवति? तत्र अनीय इति प्रत्ययः भवति। एवं तिष्ठति तत्र रूपं। प्र भा नि प्रत्यय निच् अनन्तरम् अनीय। तर्हि एवं स्थिते तत्र किं भवति? पुनः तस्य अग्रिमप्रक्रियायां किं भवति इत्युक्ते यदा नकारस्य इकारः यद् भवति तत्र एक पुक् इति आगमः भवति। एक पुक् आगमः भवति भा धातोः। तर्हि पुक् आगमः भवति चेत् तदग्रे वयं पश्यामः पुनः विस्तरेण। इदानीं केवलं भवन्तः जानन्तु, केवलं प्रक्रियां जानन्तु। प्रा भा पुक्कागमः जातः। तदनन्तरं पुनः अग्रिममस्ति प्र भा प इ निच् इ। तदनन्तरं किमस्ति? तदनन्तरम् अनीय। एवं भवति। प्र भा पुक्कागमः नकार निच् प्रत्ययस्य इकारस्य लोपः। तर्हि तत्र किं भवति? प्र भा प इ अनीय इति भवति। तर्हि किं भवति तस्य इत्युक्ते इदानीम् अहं किञ्चित् अत्र एतस्य पश्यतु। अत्र इदानीं किञ्चित् वर्णसम्मेलनं वयं वर्णयोगं कुर्मः। प्र भा पि
प्रभापि इति अभवत् खलु अनीय राइट प्रभापि अनीय इति भवति प्रभापि अनीय इति भवति तत्र प्रभापि अनीय इति भवति चेत् तत्र भापि इति धातु अभवत् तदनन्तरं पुनः तत्र किं भवति प्रभापि इत्यस्य इकारस्य गुणः भवति गुणः भूत्वा प्रभापे इति भवति अनन्तरं पुनः अयादेशः भवति तर्हि तत्र एकवारम् अहं दर्शयामि पुनरपि एकवारम् उदाहरणाय प्रभापे इति गुणः भवति अनीय पश्यतु अनीय इति भवति तत्र गुणः भवति सार्वधातुक गुणः भवति तदनन्तरं किं भवति इति पश्यामः कथं प्रक्रिया भवति अनन्तरम् अयादेशः भवति अयादेशः भवति चेत् किं भवति प्रभापनीयम् इति क्षम्यताम् अत्र अयादेशस्य विषयः एकनिमेषः क्षम्यताम् एकनिमेषः अत्र एक स्टेप् मम किञ्चित् अनवधानेन अग्रे गतम् तत्र एकं सूत्रमस्ति एकं सूत्रम् इतोपि अस्ति तद् वयम् अग्रे पठामः तत् सूत्रम् अग्रे आयाति तत्र सूत्रमस्ति नेरनिटि इति एकं सूत्रमस्ति नेरनिटि इति केवलं नोट् कृत्वा स्थापयन्तु भवन्तः एतस्य सूत्रस्य विषये अहम् अग्रिमे अनन्तरं विवरणं करिष्यामि तत्र किं भवति इत्युक्ते अत्र यः ई भवति निच् भवति तस्य लोपः भवति एतस्य लोपः भवति नेरनिटि इति तर्हि प्रभापनीयम् इति साक्षात् रूपं भवति प्रभापनीय प्रभापनीय नेरनिटि इति विषयं भवन्तः किञ्चित् मार्क् कृत्वा स्थापयन्तु यदा समयानुसारम् अहं विवरणं करिष्यामि अहम् इदानीं तत्र विवरणार्थं न गच्छामि कारणम् अस्माकं विषयः अन्यथा अग्रे न गच्छेत् तेन कारणेन वयम् इदानीम् अग्रे गच्छामः यदा सौरव जोशी तत्र उपविशति भवान् भवतः मोबैल् यन्त्रं किञ्चित् उल्टा स्थापयतु इदानीं भवान् शीर्षासने दृश्यते अत्र एतत् दृष्ट्वा मम किञ्चित् अस्वास्थ्यं भवति भवन्तं दृष्ट्वा आम् अस्तु योग्यम् अग्रे गच्छामः इदानीं तत्र एवमस्ति इदानीं तर्हि प्रभापनीयम् इति रूपं प्राप्तं तर्हि ण्यन्तस्य उदाहरणमपि अस्माभिः इदानीं दृष्टमस्ति ण्यन्तस्य उदाहरणम् इदानीं वयं दृष्टवन्तः अग्रे गच्छामः प्रभापनीयम् इति रूपानन्तरम् इदानीम् अस्माकं विषयः अस्ति तत्र इतोपि एकं वार्तिकं तत्र अस्ति तदपि दृष्ट्वा अस्माभिः अग्रिमसूत्रं प्रति गन्तव्यमस्ति तत्र पश्यतु क्षान्यः शस्य यो वा इत्युक्तम् इति अस्ति क्षान्यः शस्य यः वा इत्युक्तम् इति अयं विषयः कश्चन किञ्चित् क्लिष्टः विषयः कदाचित् किञ्चित् सावधानेन श्रोतव्यमस्ति तत्र अहं वदामि किञ्चित् मन्दमेव वदामि अहम् अधिकवेगेन न वदामि तत्र पश्यतु धातु एकः अस्ति तत्र एकः धातुः अस्ति अहं दर्शयामि पश्यतु भवतां स्क्रीन् मध्ये एकः धातुः दृश्यते चक्षिङ व्यक्तायां वाचि इति चष्टे चष्ट चक्षादे इत्यादि रूपाणि भवन्ति तस्य पश्यतु तत्र चक्षिङ आख्याने इति धातुः अस्ति व्यक्तायां वाचि वयम् आख्यानम् इत्यादि शब्दान् वयं जानीमः तद् इतः एतस्मात् धातोः भवति चक्ष धातु एवमस्ति वस्तुतः आत्मनेपदी धातु भवति तर्हि चक्षिङ धातोः अत्र दृश्यते ख्याञ् इति आदेशः भवति इति अस्ति चक्षिङ धातोः तत्र ख्याञ् इति आदेशः भवति इति अत्र दृश्यते एकं सूत्रम् अस्ति परन्तु अपरः एकः पक्षः अस्ति चक्षिङ धातोः ख्या इति आदेशः भवति इति एकः नियमः
परन्तु तत्र केषाञ्चन आचार्याणां मतमस्ति चक्षिङ धातोः साक्षात् ख्यान् इति आदेशः न भवति, तत्र क्षान् इति आदेशः भवति इति। क्षान् यकारः न शकारः भवति इति वदति। तदनन्तरं पुनः तस्य शकारस्य स्थाने यकारः आदेशः भवति इति केषाञ्चन आचार्याणां मतम्। अर्थात् साक्षात् किं भवति तत्र तत्र कथं दर्शनीयम् इति अहं न जानामि।क्षा इति भवति इति पश्यतु। एवम् एवम् अत्र क्षान् इति आदेशः भवति इति वदति। क्षान् तत्र क्षान्यः इति तत्र क्षान् इति आदेशः भवति इति वदति। ख अनन्तरं श, ख अनन्तरं श अनन्तरं ञ इति अस्ति तत्र। तर्हि तत्र एवं भवति चेत् तत्र शकारस्य पुनः किं भवति, शकारस्य स्थाने किं भवति, यकारः आदेशः भवति इति तत्र एवं केषाञ्चन आचार्याणां मतं। तद् भवन्तः अत्र द्रष्टुं शक्नुवन्ति। पश्यतु, केचन पण्डिताः अत्र ख्यान् इत्यस्य स्थाने क्षान् क्षान् इति आदेशं मन्यन्ते। तत्र एवमपि केचन वदन्ति। अन्ततो गत्वा तत्र विषयः एवमस्ति, तत्र मूलतः तत्र शकारः, शकारस्य क्षाञः शस्य यकारः भवति इति तत्र वार्तिककारस्य मतं। पश्यतु, क्षाञः शस्य वा इत्युक्तं। क्षाञः अत्र मनोरमाकारः एतस्मिन् विषये अधिकं किमपि न प्रतिपादयति। तत्र इदं कुत्र प्रतिपादितम् इति वदति, तत्र चक्षिङः, इदं चक्षिङः इति ख्यान् इति सूत्रे भाष्ये स्पष्टम् इति उक्त्वा आचार्यः तत्र अधिकं विवरणं न करोति, केवलं तावदेव उच्यते। अर्थात् किम् उच्यते, एतस्य विवरणं कुत्र प्राप्नोति इति वदति, चक्षिङः, इदं चक्षिङः ख्यान् इति सूत्रे भाष्ये स्पष्टम् इति वदति। एनिवे अहं वदामि, तत् प्रतिपादयामि। अन्ततो गत्वा किं करणीयम् अस्माभिः, चक्षिङ इति धातु, तस्य स्थाने किं भवति, चक्षिङ इति स्थाने, चक्षिङ इत्यस्य स्थाने ख इति आदेशः भवति, क्षान् इति आदेशः भवति। तत्र पश्यतु, अहम् एकवारं दर्शयामि पुनः। अत्र अत्र भवति श इति भवति। श इत्यस्य स्थाने किं भवति, इदानीं वार्तिककारस्य मतानुसारं किं भवति, यदा एवं भवति, ख्य इति आदेशः भवति, ख्य इति भवति, शकारस्य स्थाने यकारः भवति इति भवन्तः इदानीं ज्ञातवन्तः। तर्हि प्र अस्ति, प्र उपसर्गः अस्ति, तत्र किं रूपमपि दत्तमस्ति, भवन्तः पश्यन्तु। तत्र प्रख्यानीयम् इति रूपम् एतस्य कृते उदाहरणम् अस्ति। प्रख्यानीयम् इति अहं किञ्चित् अत्र दर्शयितुं प्रयत्नं करिष्यामि, कियत् सक्सेस् भवति इति अहं न जानामि, परन्तु वयं पश्यामः। प्र इति भवति, तदनन्तरं ख्य इति भवति, तदनन्तरं अनीय इति भवति। पश्यतु, प्रख्या अनीय इति भवति। इदानीम् एकः विषयः अत्र अस्ति, अस्माभिः चिन्तनीयमस्ति। तत्र अयं विषयः ख्या इत्यस्य, पश्यतु, अस्माकं रेफशकाराणाम् एकः नियमः अस्ति खलु, नकारस्य णत्वं कदा भवति, नकारस्य णत्वसिद्धिः कदा भवति, यदा रेफात् परम् अथवा शकारात् परं यः नकारः भवति तस्य णत्वं भवति इति अस्ति, भवन्तः जानन्ति, रैट्। तर्हि तन्मध्ये अट्कुप्वाङ्गणं व्यवायेपि इत्यपि अस्ति। अर्थात् व्यवायः, केषां वर्णानां व्यवायः अनुमतः अस्ति, केषां वर्णानां व्यवायः अनुमतः अस्ति। अट् प्रत्याहारस्य वर्णाः अ इ उ ऋ ए ओ ऐ औ ह य व र, एतेषां वर्णानां मध्ये व्यवधानम् अस्ति चेत् किं भवति, नकारस्य णत्वं भवति। अट् कवर्गस्य व्यवहारः अस्ति चेदपि भवति, पवर्गस्य व्यवहारः अस्ति चेदपि नकारस्य नकारः भवति, आङ् मध्ये भवति चेदपि भवति, नुमागमः भवति चेदपि भवति इति अस्माकं नियमः। तर्हि अत्र पश्यतु, किञ्चित् सावधानेन पश्यतु। अत्र र अस्ति, प्र मध्ये निमित्तं तु अस्ति,
अत्र घकारः अस्ति, कवर्गः अस्ति, चिन्ता नास्ति। तदनन्तरं या अस्ति, या अनुमतमस्ति, कारणम् अट् प्रत्याहारे यकारः अस्ति। अनन्तरं यकारः अस्ति, चिन्ता नास्ति। तदनन्तरं नकारः अस्ति, तर्हि नकारस्य स्थाने किं भवितुम् अर्हति? नकारः भवितुम् अर्हति। अत्यन्त सूक्ष्मः विषयः। एतादृशविषये वयं व्याकरणे कन्फ्यूस् भवामः। किमर्थम्? अत्र यतः पश्यतु, अत्र सर्वनियमानुसारम् अत्र नकारस्य णत्वं भवितुम् अर्हति। तर्हि प्रख्याणीयम् इत्येव रूपं भवितुम् अर्हति। तत्र किं रूपं भवितुम् अर्हति? तत्र रूपं भवन्तः पश्यन्तु, प्रख्याणीयं, प्रख्याणीयम् इति रूपं भवितुम् अर्हति, रैट्? परन्तु प्रख्याणीयम् इति रूपं न भवति। किमर्थं न भवति इत्युक्ते अत्र पूर्वत्रासिद्धम् इति कश्चन नियमः अस्ति। भवन्तः एकवारम् एकं सामान्यं विवरणमस्ति एतत् इदानीं केवलं मनसि स्थापयतु, यदा अग्रिमकाले तत् स्पष्टं भवेत्। नत्वप्रकरणम् इति अष्टाध्यायी ग्रन्थस्य अष्टमे अध्याये भवति। नत्वप्रकरणम् इति कुत्र अस्ति? अष्टाध्यायी ग्रन्थस्य अष्टमे अध्याये अन्ते भवति। तत्र एकः नियमः अस्ति, पूर्वत्रासिद्धम् इति। अर्थात् पूर्वत्रासिद्धम् इत्युक्ते तत्र एवमस्ति, तत्र तदेव तत्र आचार्यः वदति, इदं नत्वप्रकरणस्य उपरि, नत्वप्रकरणोपरि इति तत्र बालमनोरमायां तत्र किञ्चित् अशुद्धं मुद्रणं तत्र अहम् इतः दर्शयामि। तत्र पश्यतु, इद इति नत्वप्रकरणोपरि तद्बोध्यम् इति भवन्तः अत्र द्रष्टुं शक्नुवन्ति। इदानीम् अहं टेक्स्ट् दर्शितवान् अस्मि, पश्यतु अत्र नत्वप्रकरणोपरि तद्बोध्यम् इति अस्ति। नत्वप्रकरणोपरि तद्बोध्यम् इत्युक्ते एतस्मिन् विषये किमस्ति? पश्यतु अत्र क्षाञः शस्य वा इति वार्तिकं नत्वप्रकरणो इत्युक्तं नत्वप्रकरणोपरि बोध्यम्। नत्वप्रकरणविषये तत्र एक वैशिष्ट्यं नाम पूर्वं प्रति परं शास्त्रम् असिद्धम् इति अस्ति। पूर्वत्रासिद्धम् इति नियमः। इत्युक्ते केन सूत्रेण नकारस्य णत्वं भवति? कृत्यचः इति सूत्रेण नकारस्य णत्वं भवति, रैट्? कृत्यचः इति सूत्रेण नकारस्य णत्वं भवितुम् अर्हति। परन्तु अत्र कृत्यचः इति सूत्रस्य दृष्ट्या किमस्ति? तत्र शकारस्य स्थाने तत्र कथं प्रक्रिया अस्ति? भवन्तः एकवारम् अत्र पश्यन्तु। अत्र पूर्वं शकारः आसीत्, शकारस्य स्थाने यकारः आगतः, रैट्? अत्र पूर्णं यकारस्य स्थाने कः वर्णः आसीत्? भवन्तः जानन्ति? पूर्वं कः वर्णः आसीत्? क्ष। क्ष इति आसीत् खलु, क्ष। तस्य स्थाने किम् आगतं? यकारः आगतं। परन्तु कृत्यचः इति सूत्रस्य दृष्ट्या तद् असिद्धम् इति वदति। तद् असिद्धशास्त्रम्, अर्थात् तस्य दृष्ट्या तत् परिवर्तनं नास्ति। तदेक शास्त्रस्य टेक्निक् अस्ति। भवान् एवं किमर्थं भवान् एवं वदति इति न प्रष्टव्यं। कारणं शास्त्रे कुत्रचित् शास्त्रस्य प्रवृत्तिनिमित्तम् आचार्यः कुत्रचित् किञ्चित् टेक्निक् उपयोगं करोति। अन्यथा शास्त्रं पूर्णम् एतावत् भाषायाः शब्दानां महासागरः। एतस्य महासागरस्य विवरणम् अल्पैः सूत्रैः करणीयं चेत् कुत्रचित् टेक्निक्स् यूस् करणीयं भवति। सांकेतिक विषयः अस्ति। तस्मात् अत्र एवम् असिद्धशास्त्रम् इति वदति। असिद्धशास्त्रम् इत्युक्ते यदा कृत्यचः इति सूत्रस्य दृष्ट्या अत्र यकारः नास्ति, अत्र कः वर्णः अस्ति? शकारः अस्ति। तस्यैव असिद्धत्वम् इत्युच्यते। अर्थात् कृत्यचः इति सूत्रस्य दृष्ट्या अत्र यकारः एव, शकारः एव भवति, यकारः न भवति। तर्हि शकारः भवति चेत् तत्र शकारस्य व्यवधानम् अस्ति चेत् नकारस्य णत्वं न भवति। शकारः व्यवधाने न अन्तर्भवति। पश्यतु, व्यवधानं केषां केषां वर्णानाम् अनुमतमस्ति? अट्, कवर्गः, तदनन्तरं पुनः पवर्गः, तदनन्तरम् आङ्, तदनन्तरं नुम्। एतेषां व्यवधानम् अनुमतमस्ति। शकारस्य व्यवधानम् अनुमतं नास्ति। तर्हि कृत्यचः इति सूत्रस्य दृष्ट्या अत्र किमस्ति? अत्र शकारः अस्ति। कृत्यचः इति सूत्रस्य दृष्ट्या अत्र शकारः अस्ति, यकारः नास्ति। तेन कारणेन
अत्र किं न भवति अत्र अत्र तत्र शकारव्यवधानमस्ति शकारव्यवधानमस्ति इति कृत्वा तत्र नकारस्य नकारः न भवति तदेव अत्र भवन्तः टेक्स्ट मध्ये पश्यन्तु यत्त्वस्य एतत् पार्ट् पठतु यत्त्वस्य असिद्धत्वेन शकारव्यवधानात् न नत्वम् इति तत्र वाक्यं पश्यतु सूत्रार्थविवरणं सरलमस्ति मध्ये मध्ये आचार्यस्य एतादृशानां वाक्यानां रहस्य अवगमनं तद् किञ्चित् कष्टं भवति तदेव शास्त्रं वस्तुतः सूत्रं सूत्रस्य अर्थः इति अत्यन्तं सरलं तद् शीघ्रमेव भवन्तः अवगन्तुं शक्नुवन्ति परन्तु एतादृशवाक्यानाम् अर्थावगमनं तद् शास्त्ररहस्यमस्ति तद् अत्यन्तं महत्त्वपूर्णं पश्यतु अत्र विषयः स्पष्टः जातः किं किमस्ति तत्र पश्यतु पुनरेकवारं वदामि क्षान्यः शस्ययो वा इति वार्तिकं तस्य आधारेण तस्य आशयः अहं पूर्वमेव उक्तवान् किमस्ति धातु एवं पश्यतु भवन्तः चक्षिणव्यक्तायां वाचि इति धातु चक्षिणव्यक्तायां वाचि अत्र किञ्चित् मुद्रणदोषः अस्ति कुत्रचित् एतदेकं नवीनः प्रयत्नः कुत्रचित् मुद्रणदोषः अस्ति क्षाञ् इति तत्र भवति क्षाञ् इति भवति चक्षिण् इत्यस्य स्थाने क्ष इत्यस्य स्थाने यकारादेशः भवति परन्तु सः यकारादेशः कृत्यचः इति सूत्रस्य दृष्ट्या असिद्धः तेन कारणेन अत्र शकारः तेन कारणेन तत्र किं न भवति नकारस्य नत्वं न भवति इति प्रख्यानीयम् इति रूपं भवति प्रख्यानीयम् इति तत्र रूपं भवति तत्र नकारस्य नत्वं न भवति इति तस्य आशयः तावदेव तत्र विवरणं कर्तव्यम् अहं पश्यामि एतावत् पर्याप्तं भवति इति मन्ये एतस्मिन् विषये विवरणम् अग्रे वयं कालानुसारं वयम् अग्रे पश्यामः समयानुसारं पुनः इतोपि शास्त्रज्ञानं भवति चिन्ता न करणीया एतेन इदानीं वयम् एतद् उक्त्वा वयम् अग्रे गच्छामः अग्रिमः विषयः अस्माकम् अस्ति एकनिमेषः मम राइट अग्रिमं सूत्रं किमस्ति कृत्यल्युटो बहुलम् इति अग्रिमं सूत्रम् इदानीं किञ्चित् इदानीम् अस्माभिः अग्रिमं सूत्रं द्रष्टव्यं कृत्यल्युटो बहुलम् इति अस्ति सूत्रं पदद्वयं सूत्रे कृत्यल्युटः बहुलम् इति पदद्वयं द्विपदं सूत्रं कृत्यल्युटो बहुलम् इति तत्र एवमस्ति कृत्याश्च ल्युट् च तयोः इतरेतर द्वन्द्वः तत्र तस्य समासः किं भवति कृत्यल्युटः इत्यस्य समासः कृत्याश्च ल्युट् च द्वन्द्वसमासः कृत्याश्च ल्युट् च तयोः इतरेतरयोग द्वन्द्वः इतरे तत्र द्वन्द्वसमासे समाहारद्वन्द्वः अपि भवति इतरेतरयोगद्वन्द्वः अपि भवति समासप्रकरणं वयं कदाचित् अग्रे पठामः तदपि वस्तुतः बहु उत्साहप्रदायकः अस्ति तर्हि कृत्याश्च ल्युट् च तयोः इतरेतरयोगः द्वन्द्वः कृत्यल्युटः तदहं किञ्चित् मम शास्त्रप्रचारः इति मम लक्ष्यं तेन कारणेन मध्ये मध्ये अहम् अन्येषां विषयाणां प्रचारमपि करोमि उपविश्य भवताम् उत्साहवर्धनाय कृत्यल्युटः इति प्रथमा बहुवचनान्तं तदनन्तरं बहुलम् इति प्रथमा एकवचनं तत्र प्रथमा बहुवचनम् एकं परन्तु प्रथमा एकवचनम् इति अस्ति तत्र अनुवर्तते कृत् इति अनुवर्तते तत्र वयं जानीमः कृततिङ् इति सूत्रं कृततिङ् इति सूत्रात् तत्र कृततिङ् इति सूत्रात् कृत् इति अनुवर्तते अधिकारः प्रत्ययः इति अधिकारः परश्च इति अधिकारः आद्युदात्तश्च इति अधिकारः भवन्तः द्रष्टुं शक्नुवन्ति आद्युदात्तश्च तदनन्तरं धातोः इति अधिकारः एते सर्वे अत्र अधिकारः भवति तत्र तदनन्तरं पुनः अग्रे पश्यामः एकनिमेषः मम कंप्यूटर मध्ये काचित् समस्या दृश्यते अस्तु
भवन्तः द्रष्टुं शक्नुवन्ति न मम स्क्रीन् द्रष्टुं शक्नुवन्ति रैट् अस्तु अस्तु तत्र पश्यतु तत्र कश्चन नियमः एवमस्ति तत्र कृत्यल्युटो बहुलम् इति अस्ति पश्यतु वयं प्रथमं किम् उक्तवन्तः तयोः कृत्य कृत कलर्थाः इति वयं सूत्रं पठितवन्तः भवन्तः स्मरन्ति खलु द्वित्रिसूत्रेभ्यः पूर्वं वयम् एकं सूत्रं पठितवन्तः किं सूत्रं पठितवन्तः तयोः कृत्यक्तकलर्थाः इति सूत्रं पश्यतु अत्र एतत् सूत्रं वयं पठितवन्तः तत्र कश्चन नियमः उक्तः कः नियमः उक्तः कृत्यप्रत्ययाः कृतप्रत्ययाः कलर्थकप्रत्ययाः एतेषां प्रयोगः कुत्र भवति भावार्थे भवति कर्मार्थे भवति इति नियमः कृतः परन्तु सर्वदा एवमेव भवितव्यम् इति नास्ति कुत्रचित् एतं भावार्थम् अनन्तरं कर्मार्थमपि त्यक्त्वा अन्येषु अर्थेषु अपि कृत्यप्रत्ययाः भवन्ति इति एतस्य सूत्रस्य आशयः कृत्यप्रत्ययानां नियमः तु अस्ति कृत्यप्रत्ययाः तु भावार्थे अनन्तरं कर्मार्थे एव भवति इति नियमः अस्ति परन्तु कुत्रचित् बहुलम् इति उक्तं बहुलम् इति अस्माकम् एका भाषा एका पारिभाषिकं पदं बहुलम् इति वयं वदामः बहुलम् इत्युक्ते किमस्ति बहुलम् इत्युक्ते तत्र वैयाकरणानां मध्ये बहुलम् इत्यस्य एक व्याख्यानमस्ति बहुलम् इत्युक्ते तत्र अहं दर्शयामि यदा तत्र वैयाकरणानां मध्ये बहुलम् इत्यस्य एकं विवरणं तत्र पश्यतु तत्र भवन्तः लघुसिद्धान्तकौमुदी इति तत्र अस्ति अथवा बालमनोरमायामपि बालमनोरमायां नास्ति पश्यतु अत्र एकं व्याख्यानं दृश्यते पश्यतु बहुलशब्दस्य व्याख्यानं दृष्टमस्ति क्वचित् प्रवृत्ति क्वचित् अप्रवृत्ति क्वचित् विभाषा क्वचित् अन्यदेव विधेर्विधानं बहुधा समीक्ष्य चतुर्विधं बाहुलकं वदन्ति इति अस्ति बहुलशब्दस्य बहुलशब्दस्य चत्वारः अर्थाः सन्ति क्वचित् प्रवृत्ति क्वचित् अप्रवृत्ति क्वचित् विभाषा क्वचित् अन्यदेव इति तत्र बहुलशब्दस्य एवम् अर्थः स्वीकर्तव्यः तस्य आशयः कः अस्ति इत्युक्ते क्वचित् प्रवृत्ति इत्युक्ते पश्यतु एकैकः नियमः अस्ति एकस्य नियमस्य अत्र प्रवृत्ति एकस्य नियमस्य अत्र प्रवृत्ति इकः स्थाने यण् स्यात् इति तत्र एका प्रवृत्तिः अस्ति प्रवृत्तिनिर्देशः भवति एतस्य कार्यम् अत्र भवति इति परन्तु तद्विहाय अन्यत्रापि भवति कदाचित् तदेव क्वचित् प्रवृत्ति अर्थात् क्वचित् प्रवृत्ति इत्युक्ते यत्र भवितव्यं प्रवृत्ति भवितव्या तत्रापि भवति कदाचित् तत्र योग्यता नास्ति तत्रापि भवति तत् क्वचित् प्रवृत्ति क्वचित् अप्रवृत्ति भवितुं प्रवृत्ति योग्यस्थानम् अस्ति परन्तु योग्यस्थानम् अस्ति चेदपि कदाचित् प्रवृत्ति न भवति शास्त्रस्य प्रवृत्ति न भवति तस्य कृते किं वदति क्वचित् अप्रवृत्ति अर्थात् क्वचित् प्रवृत्ति यत्र योग्यता नास्ति तत्रापि भवति कुत्रचित् अप्रवृत्ति भवति कदाचित् एतद् सर्वदा न भवति एतद् केवलं कुत्रचित् अपवादनियमः कुत्रचित् किं भवति अप्रवृत्ति भवति पुनः क्वचित् विभाषा क्वचित् कुत्रचित् वैकल्पिकं भवति अर्थात् नित्यरूपेण भवितव्यं परन्तु वैकल्पिकं भवति विकल्पेन भवन्ति तर्हि तद् क्वचित् विभाषा तदनन्तरं क्वचित् अन्यदेव अर्थात् एतत् सर्वं विहाय अन्यत्र प्रवृत्तिः भवति क्वचित् अन्यदेव अर्थात् निर्धारितयोग्याम् अतिरिच्य कुत्रचित् अन्यस्मिन् अर्थे भवति इति भवति अन्यस्मिन् अर्थेपि भवितुम् अर्हति इत्यपि भवति पश्यतु इति चतुर्प्रकारेषु बाहुलकं वदति बहुलं नाम शब्दस्य अर्थः एवमस्ति क्वचित् प्रवृत्ति क्वचित् अप्रवृत्ति क्वचित् विभाषा क्वचित् अन्यदेव विधेः विधानं बहुधा समीक्ष्य
चतुर्विधं बाहुलकं वदन्ति इति अस्ति। अर्थात् प्रवृत्ति कुत्रचित् भवति योग्यता नास्ति चेदपि, कुत्रचित् योग्यता अस्ति चेदपि प्रवृत्ति न भवति, कुत्रचित् योग्यता अस्ति तथापि तत्र विकल्पेन भवति, कुत्रचित् एतत् सर्वं त्यक्त्वा अन्यत्र प्रवृत्ति भवति इति चतुर्धा भवति। अत्र किमस्ति इति वदामि। अत्र सन्दर्भः कः अस्ति? अत्र एवमस्ति, अत्र नियमः एतस्य सूत्रस्य विशेषतया अर्थः तु न दत्तः, कारणम् अर्थः स्पष्टः अस्ति। किमर्थं? कृत्यल्युटो बहुलम् इति। कृत्यप्रत्ययानां ल्युट् ल्युट् इति प्रत्ययः, ल्युट् प्रत्ययः अग्रे लुट् प्रत्ययस्य पठनं वयं कुर्मः। कृत्यप्रत्ययानां ल्युट् प्रत्ययस्य च कुत्रचित् बहुलं भवति, अर्थात् एवमेव अर्थाः भवन्ति। अस्माभिः पूर्वम् उक्तं तत्र किं कृत्यप्रत्ययाः एकं तु भावार्थे भवति, अन्यथा कस्मिन् अर्थे भवति? कर्मार्थे भवति। कर्मार्थे भवति इति अस्माभिः पूर्वम् दृष्टमस्ति। भावार्थः अनन्तरं कर्मार्थः इति द्विधा तत्र वयं दृष्टवन्तः। अहम् एकवारं दर्शयामि। भावार्थः भवति, अनन्तरं तदेकवारं भवन्तः अपि सम्यक् भावार्थः भवति, तद्विहाय पुनः कर्म इति अर्थद्वये, भावार्थे कर्मार्थे कृत्यप्रत्ययाः भवन्ति। परन्तु अन्येपि अर्थाः कारकाणि सन्ति। यदा सम्प्रदानकारकमस्ति, अपादानकारकमस्ति इत्यादि अन्ये कारकाणि, कर्तृकारकमस्ति, भवन्तः जानन्ति। तर्हि अन्यानि अपि कारकाणि सन्ति, करणकारकमस्ति इत्यादिकमस्ति। परन्तु कुत्रचित् कृत्यप्रत्ययानाम् एवं भवति, भावार्थं कर्मार्थं च त्यक्त्वा कदाचित् क्वचित् अन्यदेव कुत्रचित् अन्य अर्थेपि तस्य प्रवृत्ति भवति इति आशयः। अर्थात् भावार्थं कर्मार्थं च त्यक्त्वा कदाचित् कृत्यप्रत्ययानां प्रवृत्ति कुत्र भवति? अन्येषु अर्थेषु अपि भवति। अन्येषु अर्थेषु इत्युक्ते कदाचित् करणार्थे, कदाचित् सम्प्रदानार्थे, कदाचित् अधिकरणार्थे भवितुम् अर्हति, कुत्रचित् भवति इति कृत्यल्युटो बहुलम् इति। तस्य उदाहरणम् आचार्यः अत्र एवं दर्शयति। पश्यतु, अत्र उदाहरणमस्ति। किमस्ति तत्र? स्नानीयम् इति शब्दः, स्नानीयम् इति शब्दः अत्र अस्ति। स्नानीयम् इति शब्दः, स्नानीयम् इति शब्दस्य कथं भवति इति वयं पश्यामः। स्ना धातु, पश्यतु अत्र धातु अस्ति स्ना इति धातु। कुत्र अस्ति स्ना धातु? श्ना शौचे इति मूलधातु श्ना शौचे इति। तत्र धातोः प्रथमः षकारः भवति, तस्य सकारः भवति। धात्वादेः शः सः इति नियमः। धात्वादेः शः सः अर्थात् सर्वेषामपि यत्र यत्र धातोः आदौ षकारः भवति, तस्य षकारस्य स्थाने सकारः भवति इति नियमः। तेन षकारः भवति, तर्हि षकारः भवति चेत् नकारस्य स्थाने नकारः भवति। एवं श्ना इत्यस्य स्थाने स्ना इति प्रयोगः भवति। तर्हि मूलधातु स्ना, स्ना धातोः अर्थः कः? शौचे, स्ना शौचे इति धातु। स्नाति, स्नातः, स्नान्ति इति रूपं भवन्तः द्रष्टुं शक्नुवन्ति। अत्र अदादिप्रकरणम्, अदादिप्रकरणे परस्मैपदी धातु, अकर्मक धातु अनिट्, इट् नास्ति इति स्ना धातु। तर्हि स्ना धातोः किं भवति इति वयं पश्यामः। तत्र स्ना धातोः स्ना इति अनीय इति भवति। स्ना अनीय, स्ना अनीय इति कस्मिन् अर्थे आगतम् इति पश्यतु। स्नानीयं चूर्णम् इति उदाहरणं। स्नानीयं चूर्णं तत्र कस्मिन् अर्थे भवति? तत्र स्नानीयं चूर्णम् इत्युक्ते कः अर्थः? स्ना धातोः अनीय प्रत्ययः स्नातुं योग्यम् इति। स्नान्ति, स्नान्ति अनेन, स्नान्ति अनेन इति करणार्थे अत्र आगतमस्ति। स्नान्ति टेक्स्ट् मध्ये अस्ति, भवन्तः द्रष्टुं शक्नुवन्ति। पश्यतु, स्नान्ति अनेन इति स्नानीयं चूर्णं। तत्र पश्यतु, स्नान्ति अनेन इत्यत्र किं जातं? तत्र वस्तुतः अनेन इति करणार्थे आगतम्। स्नान्ति अनेन, अनेन इति
करणार्थः अस्ति। वस्तुतः कृत्यप्रत्ययानां कस्मिन् अर्थे प्रयोगः भवेत्? भावार्थे अथवा कर्मार्थे। परन्तु अत्र भावार्थं कर्मार्थं च त्यक्त्वा अत्र कस्मिन् अर्थे अस्ति? करणार्थे अस्ति। अत्र कः अर्थः? अत्र पश्यतु, अत्र कः अर्थः आगतः? करणार्थे भवति। कस्मिन् अर्थे? अत्र करणार्थे अस्ति। करणार्थे अस्ति। करणार्थे अत्र धातु अत्र प्रयोगः कस्य? अनियर् प्रत्ययस्य। कुत्र कुत्र भवितुम् अर्हति? मूलतः भावार्थे भवितुम् अर्हति, अन्यथा कर्मार्थे भवितुम् अर्हति। परन्तु अत्र तद्वयमपि त्यक्त्वा क्वचित् अन्यदेव इति अभवत्। क्वचित् अन्यदेव अर्थात् अन्यस्मिन् अर्थे प्रयोगः जातः। क्वचित् अन्यदेव तत्र स्मरतु, क्वचित् प्रवृत्ति, क्वचित् अप्रवृत्ति, क्वचित् विभाषा, क्वचित् अन्यदेव, विधेर्विधानं बहुधा वदन्ति, चतुर्विधं बाहुलकं वदन्ति इति उक्तं तत्र। तर्हि क्वचित् अन्यदेव आगतं। तर्हि एवम् एतेन किं भवति इदानीं? तत्र स्नानीय इति किं भवति? कः शब्दः भवति? स्नानीय इति शब्दः भवति। स्नानीय, स्नानीयं चूर्णं। चूर्णम् इत्यस्य विशेषणमस्ति। यदा स्नाति, यदा स्नानार्थं यत् चूर्णम् उपयोगं कुर्मः, स्नानस्य कृते यद् चूर्णं भवति खलु, यदा यदा फेनकस्य स्थाने यद् चूर्णम् उपयोगं करोति, स्नानचूर्णं, स्नानस्य कृते यत् चूर्णं भवति, स्नानचूर्णं, यदा भवन्तः दीपावलिकाले सर्वमेकं चूर्णम् आयाति खलु, तादृशं चूर्णं यदा स्नानस्य कृते उट्टण् उट्टण् इति किमपि वदति, तर्हि तादृश स्नानीयं चूर्णं, स्नान्ति अनेन इति स्नानीयं चूर्णम् इति अत्र करणार्थे कृत्यप्रत्ययः। तर्हि क्वचित् अन्यदेव इति। पुनः तदनन्तरं पुनः अग्रिमम् इतोपि एकम् उदाहरणं दत्तमस्ति। दानीयः विप्रः इति अग्रिमम् उदाहरणं। किमस्ति? दानीयः विप्रः इति अग्रिमं। दानीयः विप्रः इत्यत्र कथं भवति? तत्र वस्तुतः किमस्ति इति पश्यामः वयं। तत्र अस्ति, तत्र मूलधातुः अस्ति, पश्यतु, तत्र दाण धातु, तत्र पश्यतु धातुम् अत्र अहं दर्शयामि। मूलधातु दाण दाने इति धातु, भुवादिदानार्थक धातु, दा धातु भुवादिगणे अस्ति, परस्मैपदी, सकर्मक धातु अनिट् अस्ति। सकर्मक धातु अनिट्। तत्र पश्यतु, तत्र दा धातोः यच्छ इति आदेशः भवति इति कृत्वा यच्छति यच्छतः यच्छन्ति इति प्रयोगः भवति। यदा भवन्तः यच्छति इति पश्यति, तर्हि यच्छति इति धातुम् अन्विष्य गच्छति चेत् तद् न प्राप्नोति भवन्तः। तत्र भवताम् एतदेव करणीयं भवति, कारणं तत्र धातोः तत्र एवम् आदेशः भवति। कारणं दा धातु तत्र पश्यतु भवन्तः, दाण धातु, तस्य दा धातोः तत्र यच्छिति आदेशः भवति। तत्र भवन्तः द्रष्टुं शक्नुवन्ति। पश्यतु, तत्र दा शप् तिक् यच्छ इति आदेशः भवति। तत्र एतेन पाघ्रात्मा स्थाम्ना दा इत्यादि सूत्रेण तत्र किं भवति? तत्र एवम् आदेशः भवति। तर्हि दा धातोः यच्छति इति रूपं भवति। अस्तु नाम, तर्हि इदानीं वयं पश्यामः, अस्माकं हस्ते अस्ति दा इति धातु, तदनन्तरम् अनीय अनीय इति प्रत्ययः। तर्हि अत्र दा धातु अनीय इति प्रत्ययः दीयते अस्मै इत्यर्थे। दीयते अस्मै, भवन्तः पश्यन्तु, अत्र दीयते अस्मै इति अस्ति। दीयते अस्मै इति तत्र कः कस्मिन् अर्थे तत्र आगतं? दीयते अस्मै इत्यर्थे तत्र किं भवति? दीयते अस्मै, अस्मै इति कस्मिन् अर्थे भवति? तत्र सम्प्रदानमस्ति खलु, सम्प्रदानमस्ति खलु, सम्प्रदानार्थे तत्र जातं। यदा पूर्वं तु करणार्थे आसीत्, इदानीं करणार्थे नास्ति। इदानीं किं भवति? तस्मिन् स्थाने किं कस्मिन् अर्थे? सम्प्रदानं, सम्प्रदानार्थे इदानीम् अत्र प्रत्ययः आगतः। तर्हि कुत्र गतं? भावार्थः अपि गतः, कर्मार्थः अपि गतः। अत्र कस्मिन् अर्थे? सम्प्रदानार्थे अत्र अनियर् प्रत्ययः, अनियर् प्रत्ययः सम्प्रदानार्थे। पुनरपि स्मारयामि, क्वचित् अन्यदेव, क्वचित् अन्यदेव, अत्रापि क्वचित् अन्यः अर्थः, न भावार्थः न कर्मार्थः। अत्र अर्थः कः? सम्प्रदानार्थः। सम्प्रदाने, सम्प्रदानार्थे तत्र किं भवति? दा अनीय इति भवति। दा अनीय इति दा धातु अनियर् प्रत्ययः, दा धातोः अनियर् प्रत्ययः,
अनियर प्रत्ययस्य पुनः किमपि नास्ति, तत्र प्रक्रिया तु स्पष्टा अस्ति। तत्र एवं भवति, दानीय इति भवति। दानीय इति शब्दः, तत्र दानीयः इति पुल्लिङ्गशब्दः, पुल्लिङ्गशब्दः इति कृत्वा तत्र सुप्रत्ययः भवति। सुप्रत्ययस्य पुनः र इति आदेशः भवति, तदनन्तरं पुनः तस्य स्थाने विसर्गः भवति। एवं तत्र विसर्गः भवति। तर्हि किं रूपं भवति? दानीयः इति भवति। दानीय प्रथमा एकवचने सुप्रत्ययः, सुप्रत्ययस्य स्थाने ऋत्वं रकारेफः, तदनन्तरं रेफस्य विसर्गः, तथा दानीयः इति रूपं भवति। दानीयः प्रत्यय इदानीं स्पष्टः जातः इति मन्ये। तत्र एवमस्ति, तत्र तावदेव तस्मिन् सूत्रे विवरणमस्ति। स्नाति अनेन इति, तत्र स्नाति अनेन इति तत्र एवं तत्र विवरणं समाप्तं। अहं पश्यामि, वयम् अग्रे गच्छामः इति। भवतां यदि कस्यापि संशयः नास्ति तर्हि वयम् अग्रिमसूत्रं प्रति गच्छामः। एतस्मिन् सूत्रे यदि स्पष्टता जाता तर्हि केवलम् एतदेव ज्ञातव्यं, केवलम् एतत् ज्ञातव्यं। कुत्रचित् कृत्यप्रत्ययानां प्रयोगः केवलं भावार्थे अनन्तरं कर्मार्थे इति लिमिटेड्, सीमितं न भवति, मर्यादितं न भवति, क्वचित् अन्यदपि भवितुम् अर्हति इति। कुत्रचित् सम्प्रदानार्थे भवति, कुत्रचित् एतस्मिन् अर्थे भवति। तर्हि तत् महोदय कथम् एतत् सर्वं वयम् अवगन्तुं शक्नुमः इति निरन्तर अभ्यासेन अवगन्तुं शक्नोति। संस्कृतेन वक्तव्यं, संस्कृतेन सम्भाषणं करणीयं, तर्हि स्वयमेव सर्वम् आयाति। तत्र नियमानां विशेषम् एकैकं नियमं कृत्वा कंप्यूटर् मध्ये यदा स्थापयति तथा न भवति। निरन्तर अभ्यासेन एतत् मुखमायाति। अन्यथा एतत् सर्वं पठित्वा, इदानीम् अद्य पठितवन्तः, पुस्तके लिखित्वा स्थापितवन्तः, पुनः अग्रिमे वर्षे वयं पश्यामः तर्हि एतत् सर्वं नवीनमिति। अरे, कोऽपि कस्मिंश्चित् काले एतत् सर्वं प्रातःकाले प्रवचनं कृतवान् इव अहं स्मरामि, परन्तु इदानीं सम्यक् स्पष्टता नास्ति इति। यदा मम पुरातन MA छात्राः सर्वे अत्र उपविष्टाः केचन सन्ति, ते कदाचित् एतत् सर्वं पूर्वं श्रुतवन्तः। इदानीं चिन्तयेयुः, अरे विजयकुमार महोदयः एतत् सर्वं 15 वर्षेभ्यः अपि पूर्वम् उक्तवान् आसीत् इति। अस्तु, नाम भवति तद् शास्त्रस्य स्वभावः। शास्त्रस्वभावः एवमस्ति, निरन्तरं तत्र प्रवृत्तिः अस्ति, तत् तिष्ठति। अन्यथा शास्त्रं कामिनी इव अस्ति, यदि निरन्तरं न तोषयति कामिनी गच्छति। यदा कामिनी स्वभावः निरन्तरं तोषणम् आवश्यकं, यदि अन्यथा कामिनी अन्यत्र गच्छति इति अस्ति स्वभावः। तद्वत् शास्त्रस्य एवमस्ति। तर्हि अहं यद् वदामि अद्य तद् केवलं श्रुत्वा इतः त्यागेन कोऽपि लाभः नास्ति। तत्र निरन्तर अभ्यासः करणीयः। अग्रे वयं गच्छामः। कृत्यल्युटो बहुलम् इति इदानीं समाप्तं। तर्हि इदानीम् अस्माकम् अग्रिमः विषयः अस्ति। इदानीं पर्यन्तं तव्य अनियर इति सूत्रं वयं तदेव प्रकरणम् अस्माकं चलति स्म। इदानीं वयम् अग्रिमं प्रत्ययं प्रति गच्छामः। इदानीम् अस्माकं पुरतः अग्रिमं सूत्रमस्ति अचोयत् इति सूत्रम्। अचोयत् इति सूत्रम् अस्ति। अचः यत् इति द्विपदं सूत्रम्। अचः यत् इति द्विपदं सूत्रम्। अचः इति पञ्चमी एकवचनम्। अचः इति पञ्चमी एकवचनम् इति बुद्ध्या वदामि, कारणम् अचः इति षष्ठी एकवचनमपि अचः इत्येव भवति खलु। तर्हि अस्माकं कः अर्थः स्वीकरणीयः? पञ्चमी एकवचनम्। यत् इति प्रथमा एकवचनम्। अनुवृत्तिः अस्ति सूत्रे, अर्थपूर्णतायै अनुवृत्तिः अस्ति। कस्य अनुवृत्ति? कृत तिङ् इति सूत्रात् कृत् इति अनुवर्तते। अत्र कृत् इति अनुवर्तते, कृत् इति अनुवर्तते। तदनन्तरं पुनः अधिकारः अस्ति, प्रत्ययः, परश्च, आद्युदात्तश्च, कृत्याः, धातोः, एते सर्वे तत्र अधिकाराः। एतस्य सूत्रस्य एतेषु अधिकारेषु तत्र सूत्रम् अन्तर्भवति। अधिकारसूत्रमस्ति। अचोयत् इति सूत्रमस्ति। सूत्रार्थः एवमस्ति, अजन्तात् धातोः यत् प्रत्ययः भवति इति सूत्रस्य अर्थः। इदानीं किञ्चित् विशेषं, यत् इति प्रत्ययः। यत् इति प्रत्यये तत्र वयं जानीमः, तत्र यत् इति प्रत्यये तकारः अस्ति। तकारः तत्र यत् तकारः इत्यस्ति। तकारः इत्यस्ति।
तकारः इत्यस्ति तकारः किमर्थम् इत्यस्ति स्वरार्थः अस्ति तत्र विशेष अत्र प्रक्रियादशायां तस्य किमपि तथा नास्ति अत्र स्वरार्थः अस्ति तदेव तत्र उक्तं तकारः यतः तकारः यतोनावः इति तत्र अस्ति पाणिनीयं सूत्रं स्वरार्थः इति अस्ति तर्हि अवशिष्यते या तत्र प्रत्ययः अस्ति पूर्णप्रत्ययः या इति अस्ति यत् इति अस्ति तत्र परन्तु यत् इति अस्ति चेदपि तत्र तकारस्य इत्संज्ञा लोपः भवति य इति अवशिष्यते तस्मात् धातोः भवति स्वरान्त धातोः भवति स्वरान्त धातोः भवति अचः अचः अर्थात् अचः इति अचः धातोः भवति तत्र किमस्ति इत्युक्ते तत्र अचोयत् अचः इति पञ्चम्यन्तम् अचन्त धातोः सूत्रार्थं पश्यामः अचोयत् पश्यतु अचन्तात् धातोः यत् स्यात् इति अस्ति अचन्तात् धातोः यत् स्यात् अर्थात् यः धातुः अचन्तः अस्ति स्वरान्तः अस्ति तस्मात् धातोः कस्मिन् अर्थे भावार्थे कर्मार्थे कृत्यप्रत्ययः अस्ति खलु तदा सर्वदा तद् मनसि स्थापनीयं कस्मिन् अर्थे भावार्थे कर्मार्थे कृत्यप्रत्ययः तयोः कृत्यक्तफलार्थाः भावार्थे कर्मार्थे च अचन्तात् धातोः यत् स्यात् इति उक्तं यत् स्यात् इति उक्तं यत् स्यात् तर्हि तत्र स्पष्टमस्ति तत्र अधिकविवरणं करणीयं किमपि नास्ति तत्र अचन्तधातुः अस्ति वा न वा इति द्रष्टव्यं भवति अचन्तधातुः भवति अचन्तधातोः किं भवति यत् प्रत्ययः भवति यदा उदाहरणाय तत्र चेयं जेयम् इति उदाहरणद्वयं दत्तमस्ति किं किं दत्तमस्ति चेयं जेयम् इति अस्ति वयं तत्र पश्यामः अस्माकं हस्ते इदानीं वयं पश्यामः तत्र धातुः कः अस्ति इति पश्यामः यदा तत्र पश्यतु तत्र चि इति धातु चिञ्चयने इति धातुः अस्ति पश्यतु भवतां पुरतः धातुः अस्ति चि धातु चिञ्चयने इति धातु अहं बुद्ध्या एव एतत् दर्शयामि भवतां कृदन्तप्रकरण अन्तिमपर्यन्तं मिनिमं सहस्रधातूनाम् अभ्यासः भवेत् इति सहस्रधातूनाम् अशोर् करिष्यामि अहं सहस्रधातूनाम् अभ्यासः भवेत् चिञ्ज धातु कारणं वयं धातुपाठं स्वीकृत्य उपविश्य कोऽपि न पठेत् अहं जानामि यदा प्रातःकाले 7:30 अस्माकमेव कार्याणि भवन्ति तत्र धातुपाठं गृहीत्वा कोऽपि न उपविशति यस्मिन् समये इदानीं भवति तद् भवति तर्हि चि धातु चिञ्चयने भुवादि स्वादिगणे अस्ति उभयपदी चिनोति चिनुतः स्वादिगणः अस्ति खलु तेन कारणेन तत्र किं भवति तत्र भवन्तः जानन्ति तत्र विकरणप्रत्ययः भवति तत्र किं तत्र एतदपि तत्र द्रष्टुं शक्यते परन्तु अहम् इदानीं सर्वं तु न दर्शयामि तत्र श्नु इति पश्यतु अत्र स्वादिभ्यः श्नु तत्र स्नु इति तस्मिन् तत्र विकरणप्रत्ययः अस्ति स्नु इति तेन कारणेन तत्र यदा रूपम् एवं भवति चिनोति चिनुतः चिन्वन्ति उभयपदी अस्ति किमर्थम् उभयपदी अस्ति ञकारः इत्यस्ति खलु अत्र चिञ् ञकारः अस्ति चिञ् अस्ति पश्यतु ञकारः इत् भवति चेत् उभयपदी भवति यदि सूत्रे यदि धातौ ञकारः इत् भवति चेत् उभयपदी भवति भवन्तः जानन्ति स्वरितञ्ञित इति भवन्तः जानन्ति कर्तृभिप्राये क्रियाफले इति नियमः स्वरितञ्ञितः कर्तृभिप्राये क्रियाफले इति नियमः तर्हि ञकारः इत्यस्ति तेन कारणेन उभयपदी अस्ति चेत् चिनोति चिनुतः चिन्वन्ति इति रूपं भवति तदनन्तरं पुनः चिनुते चिन्वादे चिन्वते इत्यपि रूपं भवति इति रूपद्वयं भवति तर्हि ची धातु वयम् अग्रे गच्छामः इदानीं वयं प्रक्रियां पश्यामः ची धातोः यत् प्रत्ययः तदनन्तरं यत् प्रत्यये तकारस्य लोपः भवति तर्हि अवशिष्यते या तदनन्तरं किं भवति ची या इति अभवत् तत्र आर्धधातुकसंज्ञा अस्ति ची धातोः इदानीम् आर्धधातुकसंज्ञा भवति आर्धधातुकं शेषः इति सूत्रं स्मरतु कारणं तिंशित् सार्वधातुकं यत् प्रत्ययः कः प्रत्ययः यत् प्रत्ययः सार्वधातुकः वा आर्धधातुकः आर्धधातुकः किमर्थं तत्र तिङ् अपि नास्ति शित् अपि नास्ति तर्हि आर्धधातुकं शेषः इति आर्धधातुकसंज्ञा आर्धधातुकसंज्ञा भवति चेत् पुनः नेक्स्ट स्टेप् मध्ये भवन्तः वदन्तु किं भवति सार्वधातुक अर्धधातुकयोः इति सूत्रेण तत्र किं भवति गुणः भवति खलु गुणः भवति
तर्हि किं भवति गुणः भवति चेत् चे भवन्तः अपि वक्तुं शक्नुवन्ति चिन्ता नास्ति मम भवन्तः मैक् आन् कृत्वा अपि स्थापयन्ति यस्य गृहे कुक्कर् इत्यादि प्रेशर् कुक्कर् इत्यादिकं न स्थापयन्ति ते कर्तुं शक्नुवन्ति तेन चिन्ता नास्ति मम मम कोऽपि पश्यतु चेया इति जातं चेया इति जातं न तर्हि किं भवति चेया इति जातं चेत् रूपम् अभवत् तावदेव अस्ति चेयं चेय इति भवति रैट् तदनन्तरं कृत्तद्धितसमासः इति तत्र प्रातिपदिकसंज्ञा प्रथमा एकवचने तत्र सुप्रत्ययस्य पुनः किं भवति सुप्रत्ययस्य वस्तुतः सुप्रत्ययस्य किं भवति अमादेशः भवति अत्र नपुंसकलिङ्गं रूपं दत्तमस्ति तर्हि चेय किं भवति अम् इति अस्ति तत्र सुप्रत्ययस्य स्थाने अमादेशः भवति चेत् चेय अम् इति भवति चेय अम् इति भवति चेत् अग्रिमं भवन्तः जानन्ति किं चेयम् इति अमिपूर्वः इति सूत्रेण तत्र किं भवति अमिपूर्वः इति सूत्रेण तत्र पूर्वरूप एकादेशे किं रूपं भवति चेयम् इति रूपं भवति एवं प्रक्रिया भवति पश्यतु पूर्णप्रक्रिया इदानीं भवतः पुरतः अस्ति चेयम् इति अस्ति तत्र चेयं चेय गुणः तदनन्तरं तत्र चेय सुप्रत्ययः प्रथमा एकवचनस्य सुप्रत्ययस्य स्थाने नपुंसकलिङ्गम् इति भवति तत्र सुप्रत्ययस्य स्थाने अमादेशः भवति अतो अम् इति सूत्रम् अमादेशः भवति अमादेशस्य अमिपूर्वः इति सूत्रेण पूर्वरूप एकादेशे चेयम् इति रूपं भवति एवं रूपं भवति एवमेवम् अस्माभिः किं रूपं किम् अपरमेकमस्ति जेयम् इत्यपि अस्ति तत्र कः धातुः अस्ति तत्र धातुः अस्ति तत्र किमस्ति जि धातु पश्यतु धातुं दर्शयामि जि जये अभिभवे च उभयत्रापि अस्ति टु कान्कर् टु ओवर्कम् टु सर्पास् टु विन् इति एतेषु अर्थेषु कः धातुः भवति जि इति धातुः अस्ति जि जये इति भुवादिगणे अस्ति धातु भुवादिगणे अस्ति अत्र अभिभवे इति अस्ति अभिभवे इत्युक्ते न्यूनीभवनं न्यूनीकरणम् इति अर्थे तत्र भवति परस्मैपदी सकर्मकधातुः अस्ति अनिट् अस्ति तावदेव अहम् अस्मिन् विषये वदामि इदानीं तर्हि भुवादि अस्ति जयति जयतः जयन्ति भवन्तः जानन्ति आनुषङ्गिकं सत्यमेव जयते इति श्रूयते सत्यमेव जयते इति श्रूयते तद् वस्तुतः तथा व्याकरणदृष्ट्या शब्दः तद् रूपं समीचीनं नास्ति परन्तु तद् आर्षत्वात् वयं साधु इति वदामः अर्थात् आर्षप्रयोगः सः कालेभ्यः स प्रयोगः प्रचलति इति कृत्वा केवलं तस्मिन् वाक्ये जयते इति करेक्ट् अस्ति अन्यत्र कुत्रापि नास्ति अन्यत्र सर्वत्र जयति इत्येव प्रयोगः भवति परन्तु तत्र वि अथवा पर इति उपसर्गद्वयं तेन सह भवति चेत् आत्मनेपदी भवति विपराभ्यां जेहे इति एकं सूत्रं तत्र अस्ति किं सूत्रमस्ति विपराभ्यां जेहे इति विपराभ्यां जेहे इति तत्र दर्शयतु तत्र एवं द्रष्टुं शक्नुवन्ति भवन्तः इदानीं पश्यतु एतत् सूत्रं तत्र अस्ति विपराभ्यां जेहे इति तत्र विपराभ्यां जेहे इति नियमः तेन नियमेन तत्र किं भवति तत्र विपराभ्यां जेहे इति नियमः तत्र विजयते पराजयते इति रूपं भवति अस्तु नाम पर्याप्तम् इदानीम् अस्माकं हस्ते धातु अस्ति तत्र कः धातु अस्ति जी धातु अस्ति तदनन्तरं तत्र जी यत् इति भवति तदनन्तरं तस्य गुणे जे यत् इति भवति तदनन्तरं तत्र मिलित्वा जे या इति भवति जेय इति भवति जेय इति भवति प्रातिपदिकं जेय इति प्रातिपदिकं तस्मात् सुप्रत्ययस्य पुनः अमादेशः अमादेशे पश्यतु जेय अम् इति भवति मिलित्वा किं रूपं भवति भवन्तः इदानीं ज्ञातवन्तः जेयम् इति रूपं भवति पश्यतु प्रक्रिया जाता तत्र
जे यत्त जी या तदनन्तरं गुणे जे या तदनन्तरं जेय सुप्रत्ययः प्रथमा एकवचने अमादेशः अमिपूर्वः इति पूर्वरूपे जेयम् इति रूपं भवति अचो यत् इति तत्र एतावत् पर्यन्तम् उक्त्वा अद्य अहम् अत्र तिष्ठामि एतस्य किञ्चित् पदप्रयोजनविषये चर्चा अस्ति अल्पा चर्चा अस्ति तां चर्चां वयं श्वः कुर्मः।